अथ 30 सर्गः यज्ञरक्षणम्। अथ तौ देशकालज्ञा राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञावभ्रूतां कौशिकं वचः भगवन् श्रोतुमिच्छावो यस्मिन् काले निशाचरौ संशिक्षणीयौ तौ ब्रह्मन्नातिवर्तेत तत्क्षणम् एवं ब्रुवाणौ काकुस्थो त्वरमाणो युयुत्सया सर्वे ते मुनयः प्रीताः प्रशशंसुर्नृपात्मजौ अद्य प्रभृति षड्रात्रं रक्षतं राघवौ युवां दीक्षां गतो ह्येष मुनित्वं चागमिष्यति तौ च तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रौ षडहोरात्रं तपोवनमरक्षताम् उपासां चक्रतुर्वीरौ यत्तौ परमधन्विनौ ररक्षतुर्मुनिवरं विश्वामित्रमरिन्दमौ अथा काले गते तस्मिन् षष्ठे हनि समागते सौमित्रीमब्रवीद्रामो यत्तो भवसमाहितः रामस्यैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वाला ततो वेदिः सोपाध्याया पुरोहिता सदर्भचामसुस्राक्का ससमित्कुसुमोच्छया विश्वामित्रेण सहिता वेदिर्जज्ज्वालसर्द्विजा मन्त्रवच्छा यथा न्यायं यज्ञोऽसौ सम्प्रवर्तते आकाशे च महान् शब्दः प्रादुरासीद्भयानकः आवार्या गगनं मेघो यथा प्रावृषिनिर्गतः तथा मायां विकुर्वाणो राक्षसावभ्यधावतं मारीचश्च सुबाहुश्च तयोरनुचरस्तथा आगम्य भीमसङ्काशा रुधिरौघानवासृजन् तां तेनारुधिरौघेण वेदिं वीक्ष्य समुक्षितां सहसाभिद्रुतो रामस्तावपश्यत्ततो दिवि तावापतन्तो सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वथ सम्प्रेक्ष्य रामो वचनमब्रवीत् पश्य लक्ष्मणदुर्वृत्तान् राक्षसान् पिशिताशनान् मानवास्त्रासमाधौतान् अनिलेन यथा घनान् करिष्यामि न सन्देहो नोत्सहे हन्तुमीदृशान् इत्युक्त्वा वचनं रामश्चापं सन्धाय वेगवान् मानवं परमोदारामस्त्रं परमभास्वरं चिक्षेपा परमक्रुद्धो मारीचोरसि राघवः सतेन परमास्त्रेण मानवेन समाहितः सम्पूर्णं योजनशतं क्षिप्तं सागरसम्प्लवे विचेतनं विघूर्णन्तं शीतेषु बलपीडितं निरस्तं दृश्यमारीचं रामो लक्ष्मणमब्रवीत् पश्य लक्ष्मणशीतेषु मानवं धर्मसंहितं मोहयित्वा नयत्येनं न च प्राणैर्व्ययुज्यत इमानपि वधिष्यामि निर्घृणान् दुष्टचारिणः राक्षसान् पापकर्मस्थान् यज्ञघान् पिशिताशनान् इत्युक्त्वा लक्ष्मणं चाशु लाघवं दर्शयन्निव सङ्गृह्य सुमहच्छापम् आग्नेयं रघुनन्दनः सबाहुरसि चिक्षेपा सविद्धः प्राप्रतद्भुवि शेषान् वायव्यमादाय निजघाना महायशाः राघवः परमोदारा मुनीनां मुदमावहन् हत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयी पुरा अथ यज्ञे समाप्ते तु विश्वामित्रो महामुनिः निरीतिकादिशो दृष्ट्वा काकुस्तमिदमब्रवीत् कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं राममहायशः स हि रामं प्रशस्यैवं ताभ्यां सन्ध्यामुपागमत् सिद्धाश्रममिदं सत्यं कृतं राममहायशः स हि रामं प्रशस्यैवं ताभ्यां सन्ध्यामुपागमत् तत्सदिति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां
बालकाण्डे यज्ञरक्षणं नाम 30 सर्गः। अथ 31 सर्गः। मिथिलाप्रस्थानम्। अथ ताम्रजनीं तत्रा कृतार्थौ रामलक्ष्मणौ उशतुर्मुदितौ वीरौ प्रहृष्टेनान्तरात्मना प्रभातायां तु शर्वर्यां कृतपौर्वाणिकक्रियौ विश्वामित्रां ऋषिंश्चान्यान् सहितावभिजग्मतुः अभिवाद्या मुनिश्रेष्ठं ज्वलन्तमिव पावकम् ऊचतुर्मधुरोदारं वाक्यं मधुरभाषिणौ इमौ स्वो मुनिशार्दूला किङ्करौ समुपस्थितौ आज्ञापया यथेष्टं वै शासनं करवाकिम् एवमुक्त्वा सतस्ताभ्यां सर्व एवामहर्षयः विश्वामित्रं पुरस्कृत्य रामं वचनमब्रुवन् मैथिलस्य नरश्रेष्ठा जनकस्य भविष्यति यज्ञः परमधर्मिष्ठास्तत्र यास्यामहे वयं त्वं चैव नरशार्दूला गमिष्यसि अद्भुतं चाधुरधनुरत्नं तत्रैकं द्रष्टुमर्हसि तद्धि पूर्वं नरश्रेष्ठा दत्तं सदसि दैवतैः अप्रमेया बलं घोरं मुखे परमभास्वरं नास्यादेवा न गन्धर्वा नासुरा न च राक्षसाः कर्तुमारोपणं शक्ता न कथञ्चन मानुषाः धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न शेकोरारोपयितुं राजपुत्रा महाबलाः तद्धनुर्नरशार्दूला मैथिलस्य महात्मनः तत्र द्रक्ष्यसि काकुत्स्था यज्ञं चाद्भुतदर्शनं तद्धि यज्ञफलं तेन मैथिलीनोत्तमं धनः याचितं नरशार्दूला सुनाभं सर्वदैवतैः आयागभूतं नृपतस्तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैः धूपैश्चागरुगन्धिभिः एवमुक्त्वा मुनिवरः प्रस्थानमकरोत्तदा सर्षिसङ्घस्य काकुत्स्थ आमन्त्र्य वनदेवताः स्वस्ति वोस्तु गमिष्यामि सिद्धाश्रममादहम् उत्तरे जाह्नवीतीरे हिमवन्तं शिलोच्छयं प्रदक्षिणं ततः कृत्वा सिद्धाश्रममनुत्तमम् उत्तरां दिशमुद्दिश्य प्रस्थातोमुपचक्रमे तं प्रयान्तं मुनिवरं मन्वयादनुसारिणं शकटीशतमात्रं च प्रयाणे ब्रह्मवादिनां मृगपक्षिगणाश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानं विश्वामित्रं महामुनिं निवर्तयामास ततः पक्षिसङ्घान् मृगानपि ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे वासं चक्रुर्मुनिर्गणाः शोणाकुले समाहिताः तेस्तं गते दिनकरे स्नात्वाहुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदूरमितौजसः रामोऽपि सह सौमित्रिर्मुनिं स्थानभिपूज्य च अग्रतो निशसादाथा विश्वामित्रस्य धीमतः अथ रामो महातेजा विश्वामित्रं महामुनिं पप्रच्छा नरशार्दूलः कौतूहलसमन्वितः भगवन् कोऽन्वयं देशः समृद्धा वनशोभितः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः चोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलं ऋषिमध्ये महातपाः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः चोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलं ऋषिमध्ये महातपाः। ओम तत्सदिति। श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे मिथिलाप्रस्थानं नाम 31 सर्गः। अथ 32 सर्गः। कुशनाभकन्योपाख्यानम्। ब्रह्मयोनिर्महानासीत् कुशो नाम महातपाः अक्लिष्टाव्रतधर्मग्नः सज्जनप्रतिपूजकः स महात्मा कुलीनायां युक्तायां सुगुणोर्बलान् वैदर्भ्यां जनयामास चतुरः सदृशान् सुतान् कुशाभं च अधूर्ताज्रजसंवसं
दीप्तियुक्तान् महोत्साहान् क्षत्रधर्मचिकीर्षया तानुवाचा कुशः पुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियतां पालनं पुत्रा धर्मं प्राप्स्यथ पुष्कलं कुशस्य वचनं श्रुत्वा चत्वारो लोकसत्तमाः निमेषं चक्रिरे सर्वे पुराणां नृवरास्तथा कुशाम्बस्तु महातेजाः कौशाम्बीमकरोत्पुरीं कुशनाभस्तु धर्मात्मा पुरं चक्रे महोदयम् अधूर्ता रजसो रामा धर्मारण्यं महामतिः चक्रे पुरवरं नाजावसुश्चक्रे गिरिव्रजम् एषा वसुमती रामा वसोस्तस्य महात्मनः एते शैलवराः पञ्चा प्रकाशन्ते समन्ततः समागधी नदी पुण्या मगधा विश्रुता मया पञ्चानां शैलमुख्यानां मध्ये मालेव शोभते नैषा हि मागधी रामा वसोस्तस्य महात्मनः पूर्वाभिचरिता रामा सुक्षेत्रा सस्यमालिनी कुशनाभस्तु राजर्षि कन्याशतमनुत्तमं जनयामास धर्मात्मा घृताच्यां रघुनन्दन तास्तु यौवनशालिन्यो रूपवत्यः स्वलङ्कृताः उद्याना भूमिमागम्या प्रावृषीवा शतहृदाः गायन्त्यो नृत्यमानश्च वादयन्त्यश्च सर्वशः आमोदं परमं जग्मुर्वराभरणभूषिताः अथ ताश्चारु सर्वाङ्ग्यो रूपेणा प्रतिमा भुवि उद्यानमध्ये शोभन्ते तारा इव घनान्तरे ताः सर्वगुणसम्पन्ना रूपयौवनसंयुताः दृष्ट्वा सर्वात्मको वायुरिदं वचनमब्रवीत् अहं वः कामये सर्वा भार्या मम भविष्यथा मानुषस्त्वज्यतां भावो दीर्घमायुरवाप्स्यथा चलं हि यौवनं नित्यं मानुषेषु विशेषतः अक्षय्यं यौवनं प्राप्ता अमर्यश्च भविष्यथ तस्य तद्वचनं श्रुत्वा वायोरक्लिष्टकर्मणः अपहास्या ततो वाक्यं कन्याशतमथाब्रवीत् अन्तश्चरसि भूतानां सर्वेषां त्वं सुरोत्तम प्रभावज्ञाश्च ते सर्वाः किमस्मानवमन्यसे कुशनाभासुताः सर्वाः समर्थास्त्वां सुरोत्तम स्थानाच्यवयितुं देवं रक्षामस्तु तपो वयं मा भूत्सकालो दुर्मेधः पितरं सत्यवादिनम् अवमन्या स्वधर्मेण स्वयंवरमुपास्महे पिता हि प्रभुरस्माकं दैवतं परमं च नः यस्य नो दास्यति पिता स नो भर्ता भविष्यति तासां तद्वचनं श्रुत्वा वायुः परमकोपनः प्रविश्य सर्वगात्राणि भञ्जं भगवान् प्रभुः ताः कन्या वायुना भग्ना विविशुर्नृपतेर्गृहं प्रपातन् भुवि सम्भ्रान्ताः सलज्जाः साश्रुलोचनाः स च तादयिता दीनाः कन्या परमशोभनाः दृष्ट्वा भग्नस्तदा राजा सम्भ्रान्ता इदमब्रवीत् किमिदं कथ्यतां पुत्र्यः को धर्मा मम मन्यते कुब्जाः केनाकताः सर्वा चेष्टन्त्यो नाभिभाषत श्रोतुमिच्छामि तत्पुत्र्यो यस्येदं कर्मगर्हितम् एवं राजा विनिश्वस्या समाधिं सन्ददे ततः ओम तत्सदिति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कुशनाभा कन्योपाख्यानं नाम 32 सर्गः। अथ 33 सर्गः ब्रह्मदत्तविवाहः। तस्य तद्वचनं श्रुत्वा कुशनाभस्य धीमतः शिरोभिश्चरणौ स्पृष्ट्वा कन्याशतमभाषत वायुः सर्वात्मको राजन् प्रदर्शयितुमिच्छति अशुभं मार्गमास्थाय न धर्मं प्रत्यवेक्षते पितृमत्यः स्म भद्रन्ते स्वच्छन्देन वयं स्थिताः पितरं नो वृणीष्वस्त्वं
यदीनो दास्यते तव तेन पापानुबन्धेन वचनं न प्रतीच्छत एवं ब्रुवत्यः सर्वाः स्मा वायुना निहता भृशं तासां तु वचनं श्रुत्वा राजा परमधार्मिकः प्रत्युवाचा महातेजाः कन्याशतमनुत्तमं क्षान्तं क्षमावतां पुत्र्यः कर्तव्यं सुमहत्कृतम् ऐकमत्यामुपागम्य कुलं चावेक्षितं मम अलङ्कारो हि नारीणां क्षमा तु पुरुषस्य वा दुष्करं तद्धिवः क्षान्तं त्रिदेशो विशेषतः यादृशी वः क्षमा पुत्र्यः सर्वासामाविशेषतः क्षमा दानं क्षमा सत्यं क्षमा यज्ञश्च पुत्रिकाः क्षमा यशः क्षमा धर्मः क्षमयाविष्ठितं जगत् विसृज्य कन्यः काकुत्स्था राजा त्रिदश विक्रमः मन्त्रज्ञो मन्त्रयामासा प्रदानं सह मन्त्रिभिः देशे काले च कर्तव्यं सदृशे प्रतिपादनम् एतस्मिन्नेव काले तु चूलीनामा महामुनिः ऊर्ध्वरेतः शुभाचारो ब्राह्मं तप उपागमत् पश्यन्तं तं ऋषिं तत्र गन्धर्वी पर्युपासते सोमादा नाम भद्रन्ते ऊर्मिलातनया तदा स च तं प्रणता भूत्वा शुश्रूषणपरायण उवासकाले धर्मिष्ठा तस्यास्तुष्टो भवद्गुरुः सा च तां कालयोगेन प्रोवाच रघुनन्दन परितुष्टोऽस्मि भद्रन्ते न किं करोमि तव प्रियं परितुष्टं मुनिं ज्ञात्वा गन्धर्वी मधुरस्वर वाचा परमप्रीता वाक्यज्ञा वाक्यकोविदं लक्ष्म्या सुमदितो ब्राह्म्या ब्रह्मभूतो महातपाः ब्राह्मेण तपसा युक्तं पुत्रमिच्छामि धार्मिका अपतिश्चास्मि भद्रन्ते भार्या चास्मि न कस्यचित् ब्राह्मेणोपागतायाश्च दातुमर्हसि मे सुतं तस्याः प्रसन्नो ब्रह्मर्षि ददौ पुत्रमनुत्तमं ब्रह्मदत्त इति ख्यातं मानसं चूलिनः सुतं स राजा सोमदेयस्तु पुरीमध्यवसस्तदा काम्पिल्यां परया लक्ष्म्या देवराजो यथा दिवं सा बुद्धिं कृतवान् राजा कुशनाभः सुधार्मिकः ब्रह्मदत्ताय काकुत्स्था दातुं कन्याशतं तदा तमाहूय महातेजा ब्रह्मदत्तं महीपतिः ददौ कन्याशतं राजा सुप्रीतेन अन्तरात्मना यथाक्रमं ततः पाणिन् जग्राह रघुनन्दन ब्रह्मदत्तो महीपालास्तासां देवपतिर्यथा स्पृष्टमात्रे तदात् पाणो विकुब्जा विगतज्वराः युक्तः परमया लक्ष्म्या बभूः कन्या शतं तदा स दृष्ट्वा वायुना मुक्ताः कुशनाभो महीपतिः बभूव परमप्रीतो हर्षं लेभे पुनः पुनः कृतोद्वाहं तु राजानं ब्रह्मदत्तं महीपतिः सदारं प्रेषयामासा सोपाध्यायगणं तदा सोमदापि सुसंहृष्टा पुत्रस्य सदृशीं क्रियां यथा न्यायं च गन्धर्वी स्नुषास्ताः प्रत्यनन्दता स्पृष्ट्वा च ताः कन्याः कुशनाभं प्रशस्य च ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे ब्रह्मदत्तविवाहो नाम 33 सर्गः।